अच्युतं केशवं कृष्णदामोदरं रमनारायणं जानकीवल्लभम् अच्युतं केशवं सत्यभामाधवं माधवं श्रीधरं राधिकाराधितम् इंदिरामस्मृतं सुन्दरं देवकीनन्दनं नन्दजं सन्ददे विष्णवे जिष्णवे संकीने चक्रिणे रुक्मिणी रागिणे जानकी जानये वल्लवी वल्लभायाचिताय त्वने कंसविध्वंसिने वंसिने ते नमः कृष्ण వాళ్ళ స్కూల్లో నండి नारायण श्रीपते वासुदेवाजिता श्रीनिधे अच्युता वल्लभे भगवदोक्षजा वरकारायका द्रौपदी रक्षका सशोभिता सीतया शोभिता दण्डकारण्यभूवन्यता कारणं लक्ष्मणेनान्वितो वारणैः सेवितो गस्य सम्पूजितो राघवः पातु माम् అయిపోయిందా మిస్